न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भूत्यो न भर्ता न जाया न विद्या न वृत्तिममेव गतिस्त्वं गतिस्त्वं त्वमेका भवानी। भवाब्धिपारे महादुःखभीरुः पपात प्रकामी प्रलोभी प्रमत्त कुसंस्कारपाश प्रबद्ध सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि दानं न च ध्यानयोगं न जानामि तन्त्र न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि माता गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुकर्मी कुसंगी कुबुद्धि कुदास कुलाचारहीना कदाचारलीना कुदुष्टि कुवाक्य प्रबन्ध सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले चान्नळे पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रवाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अनाथो दरिद्रो जरारोगभुक्तो महाक्षीणदीन सदा जाड्यवत्र विपत्तो प्रविष्टं प्रणष्टं सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी।